अभिनन्दनं व्याहरामो वयम्। वार्तावल्याः यशस्वी पदक्रमाय प्रेरणा रूपेभ्यः प्रियदर्शकेभ्यः सामोदं संसूच्यन्ते भवन्तः यद् भवतां स्नेहरसधाराभिः सुपोषितया वार्तावल्या इदानीं यापितः वर्षद्वयावधिः। भवतां समेषां स्नेहोऽयम् अनुदिनं द्विगुणी भवतु इत्येव कामयन्तः स्वागतं व्याहरामो वयं भवद्भ्यः दर्शकेभ्यः अस्मिन् अङ्के। रेखे नैकवारं दर्शकैः स्वीय प्रतिक्रियाभिः वार्तावल्याः वैशिष्ट्यानां तथा चैव अपेक्षित परिष्काराणां विषयेपि व्याख्यापितमस्ति। मन्ये अस्मिन् जगति नास्ति गुणावगुणविरहितं किमपि वस्तु जातम्। सत्यप्रिये स्वीयाभिधानानुरूपमेव सत्यं प्रियञ्च उक्तं भवत्या। संसारेऽस्मिन् नास्ति कश्चिदपि पदार्थः अर्थशून्यः, यतोहि अमन्त्रमक्षरं नास्ति नास्ति मूलमनौषधम् अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः। कोई अक्षर ऐसा नहीं है जिससे मंत्र न शुरू होता हो, कोई ऐसा मूल नहीं है जिससे कोई औषधि न बनती हो, और कोई भी आदमी अयोग्य नहीं होता, उसको काम में लेने वाले या जोड़ने वाले ही दुर्लभ हैं। There is not a single letter which does not form a useful sentence, no element which does not constitute a useful compound, and not a single person who is not useful. Only a good leader or manager of human qualities is needed. योजकस्तत्र दुर्लभः मास्तु अद्यतनाङ्कोऽपि नियोजनरहितः। तर्हि नयामः इदानीं सकलानपि दर्शकान् प्रवाहि वार्ताः प्रति। देशेन शुक्रवासरीय निशीथात् करव्यवस्थायाः नूतनयुगे पदमुपन्यस्तम्। वस्तुसेवाकरस्य प्रवर्तनेन सहैव देशे समानकर समानविपणि व्यवस्था प्रवर्तिता अस्ति। राष्ट्रपत्युपराष्ट्रपति प्रधानमन्त्रिणाम् उपस्थितौ प्रमुखकार्यक्रमः संसद्भवनस्य केन्द्रीय सभागारे समायोजितः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अहमदाबादे ट्रान्स्चेरिया इति विशेषक्रीडागारः उद्घाटितः। क्रीडासन्दर्भे तेन प्रतिपादितं यत् क्रीडकान् प्रति आदरसम्मानभावः अस्मदीयराष्ट्रस्य तथैव च प्रत्येकमपि परिवारस्य परम्परारूपो वर्तेत। प्रधानमन्त्री नरेन्द्रमोदी गुजराते गान्धीनगरे टेक्सटाइल इंडिया इति ऐषमः वस्त्रोद्योगसमारोहम् उदघाटयत्। तेनोक्तं यत् वैश्विकार्थव्यवस्थायां भारतं निवेशार्थम् आकर्षककेन्द्रत्वेन आविर्भूतमस्ति। इतः पूर्वं प्रधानमन्त्रिणा मोडासास्थले जलपरियोजनाद्वयं समेत्य परियोजनाचतुष्कमुद्घाटितम्। विदेशमन्त्रालयेन भूटानं निकषा चीनसेनानाम् आक्रमकव्यवहारः कट्वालोचितः। उक्तं च यत् डोक्लाम् क्षेत्रे चीनसैन्यानां निर्माणकार्यं भारतसुरक्षायै महतर्जनारूपम्। दिल्ली विकास प्राधिकरणेन नूतना आवास परियोजना प्रवर्तिता। प्रसङ्गेऽस्मिन् पौरविकासमन्त्री एम वेङ्कय्या नायडू न्यगादीत् यत् समेऽपि आवासाः हरितभवन मानकानुरूपं निर्मिताः। प्रधानमन्त्रिणा प्रतिपादितं यत् गोरक्षणव्याजेन हिंसाचारः न कथञ्चिदपि सहिष्यते। अचिरमेव कतिपय हिंस्रघटनानां पृष्ठभूमौ प्रधानमन्त्रिणः प्रतिपादनमिदं महत्वपूर्णं मन्यते। पाकिस्तानेन संघर्षविरामोल्लङ्घनपूर्वकं बारामुल्ला क्षेत्रे नियन्त्रणरेखां निकषा सेनानाम् अग्रिमास्थानकानि आवासीयक्षेत्राणि च आक्रान्तानि। तत्र महिलैका आहता। अवैध प्रवासिनो निरोद्धुम् अमेरिकीय प्रतिनिधिसभया राष्ट्रपतेः डोनाल्ड ट्रम्पस्य समर्थनयुतं विधेयकद्वयं सम्मतम्। वार्षिकी अमरनाथयात्रा आरब्धा। जम्मूकश्मीरे सोनमर्गे बाल्टाल क्षेत्रात् आद्यः भाविकगुल्मः प्रस्थितः। यात्रामार्गे आधारशिबिरेषु च सुरक्षाव्यवस्था सुदृढतामापादिता। विगतमासे सप्तविंशे दिने दिल्ली संस्कृत अकादमी द्वारा संस्कृत साहित्य सेवा सम्मान कार्यक्रमः समायोजितः। अवसरेऽस्मिन् प्रोफेसर वागीश शास्त्री बहुमानेन अनेन गौरवान्वितः। सत्यप्रिये अपि जानासि चेत् निवारय इमां मम आशङ्काम्। कस्य खलु काव्यकारस्य साहित्यरसप्रवाहे चिरन्तन रसामृतमिव आपीयते संस्कृतज्ञै? कोऽत्र सन्देहः? संस्कृतविश्वे नैके सन्ति लब्धकीर्तयः कवयः, यैः स्वीय काव्यप्रतिभया संस्कृतजगदिदं रसापूरितम्।
परं रेखे तथ्यं तु इदमेव यत् पुरा कवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठितकालिदासः। अहो सम्यगाकलितः त्वया मम मनसः विचारः। पुरा इदानीम् उत वा कदापि नूनं सर्वदैव पाठकानां श्रोतॄणां वा हृतसिंहासनेषु महान् कविरयं कनिष्ठकाधिष्ठित एव राजिष्यते। कविता कामिनी कान्तः कालिदासः कस्य नावर्जयति चेतः सचेतसः। तस्य काव्यसौन्दर्यं प्रेक्षं प्रशंसन्ति सहृदयाः सुधियस्तस्य कलाकौशलं। कालिदासस्य सूक्तयः सुधासिक्ताः मञ्जर्यः इव चेतोहराः। महाकविरेषः संस्कृतसाहित्यस्य अनर्घ्यं रत्नम्। संसारेऽस्मिन् कालिदासस्य 7 ग्रन्थाः प्राधान्येन प्रसिद्धाः। तत्र 3 सन्ति नाट्यग्रन्थाः: अभिज्ञानशाकुन्तलं, विक्रमोर्वशीयं, मालविकाग्निमित्रञ्च। महाकाव्यद्वयमस्ति रघुवंशं, कुमारसम्भवञ्च। अस्मिन्नेव क्रमे गीतिकाव्यद्वयं प्रथते मेघदूतम्। आषाढस्य प्रथमदिवसे मेघमालिष्टसानुं वक्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श। अथ च ऋतुसंहारम्। एतेषु ग्रन्थेषु सर्वाणि छन्दांसि, सर्वे रसाः, सर्वे शृङ्गाराः, सर्वे अलङ्काराश्च समाहिताः। तत्र अभिज्ञानशाकुन्तलं तु कालिदासस्य प्रतिभायाः परिपाकेन, भाषामाधुर्येण, भावसौष्ठवेन, सरसता सम्पादनेन च सर्वातिशायि। कथ्यते च कालिदासस्य सर्वस्वम् अभिज्ञानशाकुन्तलम्। अपि च काव्येषु नाटकं रम्यं, तत्र रम्या शकुन्तला, तत्रापि च चतुर्थोऽङ्कस्तत्र श्लोकचतुष्टयम्। रसनिरूपणे विदग्धः कालिदासः शकुन्तलायाः लावण्यविषये वर्णयति। राज्ञः दुष्यन्तस्य रम्या भावाभिव्यक्तिर्भवति। तव न जाने हृदयं, तव न जाने हृदयं, मम पुनः कामो। विक्रमोर्वशीयमपि नाटके उर्वशीपुरुरवसोः रम्या कथास्ति निरूपिता। अथ मालविकाग्निमित्रमिति नाटके च मालवेशमाधवसेनस्य भगिन्याः मालविकायाः जीवनस्य वर्णनम् अद्भुतरीत्या कृतम्। कालिदासस्य आद्ये महाकाव्ये कुमारसम्भवे शिवपार्वत्योः कामदेवस्य बाणानाञ्च मनोरमं वर्णनं प्राप्यते। अथ ऋतुसंहारे षण्णामपि ऋतूनां मनोमोहकं वर्णनं ललित सरल सरस संस्कृत श्लोकैः कृतम्। दूतकाव्यं गीतिकाव्यं च प्रकीर्त्यते मेघदूतम्। अस्य पूर्वमेघः उत्तरमेघश्चेति 2 भागौ। अत्र हि शापितः कश्चन कुबेरसेवकः यक्षः पत्नीविरह व्याकुलो भूत्वा तस्याः सकाशं साक्षात् मेघमेव दूतरूपेण प्रेषयति। अपरञ्च अद्वितीयं महनीयं महाकाव्यं विद्यते रघुवंशम्। रघुवंशं वस्तुतः कालिदासस्य कवित्वपरिपाकस्य चरमोत्कर्षः। उपमा कालिदासस्य इति सूक्तिरेषा प्रथिता। उपमा प्रयोगे कालिदासस्य अपूर्वं वैशारद्यम्। उपमा ह्येषा सौदामिनी इव विद्योतते तस्य विपुले वाङ्मये,
या हि काव्यशरीरेऽपि आदधाति महतीं मञ्जुलताम्। उपमा प्रयोगे चातुर्येणैव कालिदासः दीपशिखा कालिदासः इति नाम्नापि विख्यातः। राज्ञा दिलीपेन कृता गोसेवापि अनन्यत्र दृष्टा अभूतपूर्वा च वर्तते। स्थितामुच्चलितः प्रयातां निषेदुषीमासनबन्धधीरः जलाभिलाषी जलमाददानां छायेव तां भूपतिरन्वगच्छत्। रेखे यः कोऽपि कथं कारमपि ज्ञानदीपेन अज्ञानान्धकारं दूरीकरोति सः गुरुः सर्वथा वन्दनीयः। यथा चास्मदीयः सहज सरलरीत्या शिक्षादानरतः गुरुः डॉक्टर भट्टमहोदयः। एहि उपसरावः शिक्षणकक्षां प्रति। नमस्कारः। अद्य पुनः वार्तावल्याः संस्कृतशिक्षणक्रमे भवतां हार्दं स्वागतं। पूर्वकक्षायां वयं वाक्यप्रयोगविषये पठितवन्तः। अद्य पुनः वाक्यप्रयोगविषये पठिष्यामः। अद्य अधिकः तापः वर्तते। तत्र आकाशे सूर्यः तपति। आकाशे सूर्य ऊष्मः तत्र तापः वर्तते। अधुना कक्षे तापः वर्तते। अहं व्यजनं चालयित्वा तत्र तापं दूरीकरोमि। एतत् करव्यजनम्। एतत् च विद्युद्व्यजनम्। एतत् विद्युद्व्यजनेन शीतलः वायुः प्रवहति। तत्र तापेन स्वेदः निस्सरति। तापेन निस्सरति। तत्र नासिकास्वेदः, मस्तिष्कस्वेदः, करस्वेदः, तत्र व्यजनेन स्वेदः दूरीभवति। व्यजनेन एवं हि एषः शीतकः, एषः शीतकः अथवा शीतकं, शीतकः अथवा एवं हि एतत् वातानुकूलकम्। एतत् वातानुकूलकम्। वातानुकूलकेन अपि तापः शान्तः भवति। यदा जनाः मार्गे गच्छन्ति तदा सूर्यतापेन तप्ता भवन्ति। तदा ते सूर्यतापेन तदा ते छत्रं धारयन्ति। तदा ते छत्रं धरन्ति। छत्रेण अपि सूर्यतापः दूरीभवति। एवं हि पथिकः मार्गे गच्छति, सः वृक्षछायां स्वीकरोति, तत्र उपविशति। एवं हि यदा जनाः मार्गे गच्छन्ति तदा नारिकेलरसं पिबन्ति। किं पिबन्ति? यदा बालाः तप्ता भवन्ति तदा ते किं खादन्ति? तदा ते पयोहिमं खादन्ति। पयोहिमं खादन्ति। यदा मार्गे गच्छन्ति सूर्यतापः भवति तदा जनाः इक्षुरसं पिबन्ति। किं पिबन्ति? यदा जनाः मार्गे गच्छन्ति तदा शीतपेयं पिबन्ति। किं पिबन्ति? यदा वयं श्रमं कुर्मः तदा स्वेदः आयाति। किम् आयाति? शरीरात् स्वेदः निस्सरति। तदा शरीरात् स्वेदः निस्सरति। वयं शीतलं जलं पिबामः। तदा शीतले जले स्नानं कुर्मः। साम्प्रतम् एते शब्दाः सन्ति। कर्कटी इति ककड़ी इति हिंदी भाषायां वदन्ति। कर्कटी। यदा तप्ता भवामः तदा कर्कटीमपि खादामः। गृञ्जनं गाजर इति हिंदी भाषायां। गृञ्जनरसमपि पिबामः। आम्ररसमपि पिबामः। आम्रं। खर्बूजमपि खादामः। तरबूजमपि खादामः। नारिकेलरसं पिबामः।
निम्बूकमपि खादामः, निम्बूकरसमपि पिबामः, इक्षुरसं पिबामः। शर्करां मेलयित्वा तत्र जलमपि पिबामः, तत्र रसमपि पिबामः, तत्र दधिम् अपि पिबामः। शीतपेयं पयोहिमम्। एवं ही वातायनं गवाक्षात् वायु आयाति। सम्यक् साम्प्रतम् एकं गीतम्। अयं ग्रीष्मकालः निधागः प्रचण्डः, तपत्युग्रसूर्यः चतुर्दिक्षु तापः, धरा मृत्तिकोष्णा प्रतप्तश्च वायुः, तपन्याति छायां वृणीते सुपान्थः, ऋतो ग्रीष्मकाले भुवो सूर्यतापे, श्रमश्चेत् भवेद्वे वपुष्वेद युक्तम्, जलं शीतलं पातुमिच्छन्ति जीवाः, जनाः ग्रीष्मतप्ता वितन्वन्ति छत्रम्, अयं ग्रीष्मकालः निदाघः प्रचण्डः। शोभनं सम्पन्नायं कक्षा आगामी सप्ताहे पुनः समागमिष्यामः। तावत्पर्यन्तं नमस्कारः। सत्यप्रिये अपि ज्ञातं किं किं कुर्वन्ति जनाः प्रचण्डनिदाघे, शारीरिकतापं कथं दूरीकुर्वन्ति? तत्तु सम्यग् अवहितं, परं मानसिकसन्तापनाशाय किं कर्तव्यं? सत्यप्रिये तत्कृते आनन्दः अवाप्तव्यः, तदर्थञ्च अग्रे सर्तव्यं परिधिप्रभागं प्रति। समीचीनं। चलचित्रजगतः चर्चा अस्ति अद्य। कोऽस्ति जनः अद्य न हि त्वं प्रभागे संस्मरणीयः? सत्यप्रिये लोके जनाः कीदृशं पुरुषं स्मरन्ति? नूनं सज्जनानेव। नैव, दुर्जनान् अपि संस्मरन्ति जनाः। कथं? केचन जनाः लोकव्यवहारेषु नायकरूपाः सन्तोपि अभिनयजगति पुनः पुनः खलनायकरूपेण भूमिका निर्वहण कारणात् जनानां स्मृतिपटलेषु दुर्जनत्वेनैव अंकिताः सन्ति। एष्वेव तथोक्त दुर्जनेषु मूर्धन्योऽस्ति मोगेम्बो अभिधानेन विश्रुतः अमरीशपुरी। तस्मै एव च कल्पते अद्यतनः स्मरणाञ्जलिः। विंशशताब्दे चलचित्रजगति लब्धयशाः खलनायकः आसीत् अमरीशपुरी। अमुना हि खलत्वं वस्तुतः साकारीकृत्य स्वीयपात्राणि अविस्मरणीयताम् आपादितानि। एष्वेव अन्यतमं खलपात्रं मोगेम्बो नामधेयं तु तदीय परिचयरूपमेव सिद्धम्। प्रभाविनी मुखाकृतिः, धीर गम्भीरः स्वरः, अनुपमेयश्च अभिनयः, गुणान् इमानेव आश्रित्य चलचित्रजगति खलु भूमिकाभ्यः नूतनायामः उपपादितः अभिनेत्रा अमरीशपुरिणा। इसने शेर के जबड़े में हाथ डालने की कोशिश की है। कौन है वो जो मेरे आदमियों का खून करके उनके खून की स्याही से अपने मौत के परवाने पर दस्तखत कर रहा है? कस्मैचित् चलचित्राय व्यक्तित्व परीक्षणे असफलतां गतेन अमुना कस्मिंश्चित् जीवना गोपसमवाये आजीविका आरब्धा। सममेव च रङ्गमञ्चेऽपि असौ सक्रियताम् आपद्यत। प्रेमपुजारी इति चलचित्रम् आधृत्य स्वीयाभिनयकर्मणि सम्प्रवृत्ताय अमरीशाय कलात्मकचलचित्राणि अधिकतरं रोचन्ते स्म। विविधासु श्याम बेनेगल चलचित्रकृतिषु तेन खलनायकभूमिकाः अभिनीताः। अरे कब तक शर्माएगी तू? गतशताब्दीये अष्टमे दशके अमरीशस्य प्रभावः अभ्युन्नतिपरः संवृत्तः। बहुत कह चुके आप लोग। लड़की दे रहा हूं, कोई अनाज की बोरी नहीं जो खरीदने आए हैं आप। तराजू लेकर तोड़ने वालों के घर नहीं भेजना हो। व्यावसायिक चलचित्रेषु अमिताभ बच्चन,
धर्मेन्द्र, विनोद खन्ना, सनी देओल समैः कलापटुभिः नायकैः सह अभिनयपाटवे तुल्यः परिज्ञायते स्म अमरीशः। क्या कोई बेचे, क्या कोई बांटे, अपने दामन में सिर्फ है कांटे और दुकानें हैं सिर्फ फूलों की। विविधासु स्वीय भूमिकासु स्वकीय वेशभूषार्थम् अमरीशपुरिणा बहु वैविध्यम् उपकल्पितम्। इदं च प्राचुर्येण लोकप्रियतां गतम्। मिस्टर इंडिया चलचित्रे नायकस्य अनिल कपूरस्य नाम तु मन्ये अङ्गुलीगण्याः एव स्मरन्ति, परन्तु तत्रत्यः मोगेम्बोः तु खलनायकत्वेन अमरत्वम् आपन्नः। मोगेम्बो खुश हुआ। हॉलीवुड चलचित्रोद्योगे निर्मिते गान्धी, इंडियाना जोन्स एंड टेम्पल ऑफ डूम्स इति चलचित्रद्वये अभिनीतभूमिका माध्यमेन अमरीश पुरी अन्ताराष्ट्रियस्तरे स्वीयाभिनय प्रावीण्यं प्रमाणितवान्। You don't believe me? You will, Dr. Jones. You will become a true believer. खलनायक भूमिकाः इव चरित्र भूमिकाः अपि अमरीशेण सहजाभिनयेन प्रतिष्ठाम् आपादिताः। जा सिमरन जा, जा जी ले अपनी जिंदगी, जा बेटा जा। चलचित्रानुरागिणस्तु अभिनयक्षेत्रे अमरीशस्य खलत्वम् अपि आत्मीयतया चिराय संस्मरिष्यन्ति। ये दुनिया एक दुल्हन, ये दुनिया एक दुल्हन, दुल्हन के माथे की बिंदिया। ये मेरा इंडिया, ये मेरा इंडिया। सत्यं खलनायक भूमिका स्यात् उतमा वात्सल्याभिभूत पितुः चरित्र निरूपणं वा। स्वीय सशक्ताभिनय कौशलेन अमरीशः सर्वदा सर्वेषां हृन्मन्दिरेषु विराजयिष्यते। वार्तावली पक्षतः एतस्मै कुशल कलाकाराय विनम्रोऽयं स्मरणाञ्जलिः। रेखे खलनायकाभिनयार्थं ख्यातिं गतेन अमरीशपुरिणा कालान्तरेण चरित्रभूमिकासु अपि स्वीयम् अभिनयपाटवं प्रमाणितम्। अस्तु तावत् अद्य पुनः सद्यस्तन स्पर्धा गीतस्यापि स्मारणं विधातव्यमस्माभिः। दर्शकाः सज्जी भवन्तु भवन्तः गीतस्यास्य अनुवादाय। मीत ना मिला रे मन का, मीत ना मिला रे मन का। कोई तो मिलन का, कोई तो मिलन का करो रे उपाय। मीत ना मिला रे मन का, मीत ना। अनुवादस्य कृते अन्तिमावधिरस्ति जुलाई मासिकः 3 दिवसः। निर्णयोद्घोषणं च तदनु 8 दिनाङ्के विधास्यते। वार्तावल्याः द्विवर्षात्मिका यात्रेयं भवता कृपानुग्रहैः संस्मरणीयास्ति सिद्धा। अस्मदीयानि प्रमुख प्रेरणास्रोतांसि वर्तन्ते भवदीय स्नेहाप्लावितपत्राणि। यथा च संस्कृत रैप भक्तिमाला सर्जकेन भामा रमणेन लिखति यत् अहं प्रायशः वार्तावलीम् अवलोकयामि, तत्र मधुराष्टकं रैप प्रस्तुतिः बहु रुचिकरी आसीत्। एवंविध गीत प्रस्तुतिः युववर्गाय संस्कृताभिरुचिवर्धिनी सेत्स्यति इत्याशासे। अनुगृहीतास्ति वार्तावली। दर्शकाः अस्मदीय फेसबुक ट्विटर पटलेषु अपि भवद्भिः प्रदीयमानम् अधिकाधिक प्रोत्साहनमधिकृत्यापि कृतज्ञाः वयम्। साम्प्रतं च प्रयामो वयम् आगामि सप्ताहे पुनरागमनाय। वर्षानन्दमासेवमानाः नीरुजाः सन्तु सर्वे। नमो नमः।
सुसभ्य सदसि नैव प्राप्त प्रियः अतमदिरालयमहं गतो आं च सहचराश्चषक मञ्चिका स्थाल सस्वरः भो त्वमेहि चारम्भय सम्भाषण मध्ये विश्वासमसाध्य मम सङ्गे करग्रहेणात् विरमवेन्दमेन्निति नृतिभङ्गे ननु गायामि यत्प्रिय त्वं वेत्सि यत्त्वामि हे विवलारतिस्तेस्ते निर्मलकृतिर्मत्कृते राममत्पदं चान्वेहि चिन्तयमरम्ये स्यामत्तो हि वदकान् मा भव विकथनः आलिङ्ग्य मां ततो पतहे मत्तनुषी ग्राममत्पदं चान्वेहि ग्राममत्पदं चान्वेहि मम सङ्गो अङ्गे ते नोदकर्षौ चुम्बके मम हृदयं चास्फलते मम शक्तिस्ते काये गतनिशिकक्षे मे त्वं रथसुरभितमस्तरणं प्रतिदिनमन्वेष्यस्मि नव्ये मम शक्तिस्ते